मित्राणि नमो नमः। सम्भाषणवर्गस्य अनन्तरं प्रगतशिक्षणाय अभ्यासपुस्तकं वयं पठितुं शक्नुमः। मित्राणि, वयम् इदानीं तृतीयाविभक्तेः अभ्यासं कुर्मः। तृतीयाविभक्तेः प्रयोगः कुत्र भवति इत्युक्ते, वयं काञ्चित् क्रियां कुर्मः चेत् क्रियायां यत् साधनम् अस्ति, उपकरणम् अस्ति, तस्य तृतीयाविभक्तिः भवति। यथा हस्तः, सः हस्तेन कार्यं करोति। अन्यानि अपि वाक्यानि वदामः। सीवनयन्त्रं, सा सीवनयन्त्रेण वस्त्रं सीव्यति। लोकयानं, जनाः लोकयानेन प्रयाणं कुर्वन्ति। स्यूतः, एषः स्यूतेन वस्तूनि आनयति। हस्तः स्यूतः इति पुल्लिङ्गशब्दः। सीवनयन्त्रं लोकयानम् इति नपुंसकलिङ्गशब्दः। पुल्लिङ्गशब्दानां नपुंसकलिङ्गशब्दानां च तृतीयाविभक्तौ रूपं समानं भवति। यथा हस्तेन, सीवनयन्त्रेण, लोकयानेन, स्यूतेन इति। अग्रे द्विचक्रिका, भारती द्विचक्रिकया विद्यालयं गच्छति। कुञ्चिका, एषा कुञ्चिकया तालम् उद्घाटयति। द्विचक्रिका, कुञ्चिका, सञ्चिका इत्यादि शब्दाः सन्ति चेत् आकारान्तस्त्रीलिङ्गशब्दाः, तेषां तृतीयाविभक्तौ द्विचक्रिकया, कुञ्चिकया, सञ्चिकया एवं रूपाणि भवन्ति। अग्रे अस्ति कर्तरी, सौचिकः कर्तर्या वस्त्रं कर्तयति। दूरवाणी, आपणिकः दूरवाण्या सम्भाषणं करोति। अङ्कनी, बालिका अङ्कन्या चित्रं लिखति। कर्तरी, दूरवाणी, अङ्कनी इत्यादयः ईकारान्तस्त्रीलिङ्गशब्दाः, तेषां तु रूपाणि कर्तर्या, दूरवाण्या, अङ्कन्या, लेखन्या इति क्रमेण भवन्ति। अत्र वयं सः इत्यस्य प्रयोगं कदा कुर्मः इति चेत्, सः पुत्रेण सह आपणं गच्छति। पिता आपणं गच्छति, सः स्वयं न गच्छति, पुत्रेण सह आपणं गच्छति। सा सख्या सह विद्यालयं गच्छति। अत्र विशेषः नाम, यदा सः इत्यस्य प्रयोगं कुर्मः तदा पूर्वतनशब्दस्य तृतीयाविभक्तिः वक्तव्या भवति। एतद्विषये एव अग्रिमः अभ्यासः अस्ति। उदाहरणं दृष्ट्वा तादृशवाक्यानि लिखतु इत्यस्ति। लिखन्तु अथवा भवन्तः वदन्तु। रामः रावणः युद्धं कृतवान्। रामः रावणेन सह युद्धं कृतवान्। लक्ष्मणः रामः वनं गतवान्। लक्ष्मणः रामेण सह वनं गतवान्। गोपालः माधवः अभ्यासं करोति। गोपालः माधवेन सह अभ्यासं करोति। अहं मित्रं नाटकं पश्यामि। अहं मित्रेण सह नाटकं पश्यामि।
एषा सीता तिष्ठति। एषा सीतया सह तिष्ठति। सुरेशः भगिनी सम्भाषणं करोति। सुरेशः भगिन्या सह सम्भाषणं करोति। माता पुत्री कार्यं करोति। माता पुत्र्या सह कार्यं करोति। अध्यापकः छात्राः प्रवासार्थं गतवान्। अध्यापकः छात्रैः सह प्रवासार्थं गतवान्। लता सख्यः क्रीडति। लता सखीभिः सह क्रीडति। वयं ज्ञातवन्तः छात्रेण इति एकवचने, बहुवचने छात्रैः, मित्रेण इति एकवचने, बहुवचने मित्रैः इति। स्त्रीलिङ्गशब्दः चेत् बालिकया इति एकवचने, बहुवचने बालिकाभिः इति। ईकारान्तशब्दः अस्ति चेत् सख्या इति एकवचने, सखीभिः इति बहुवचने रूपाणि भवन्ति। मित्राणि, अत्र एकः विशिष्टः अभ्यासः अस्ति। अत्र कानिचित् वाक्यानि सन्ति। वाक्येषु बहूनि पदानि सन्ति। तानि पदानि अन्वयक्रमेण न सन्ति, अव्यवस्थितानि सन्ति। सूचना अस्ति, एतेषु वाक्येषु पदानि अव्यवस्थितानि सन्ति, तानि व्यवस्थितानि लिखतु। यथा करोति सः दिनेशः मित्रैः प्रतिदिनम् अभ्यासम्। दिनेशः प्रतिदिनं मित्रैः सह अभ्यासं करोति। आगतवान् सः कः भवता। भवता सह कः आगतवान्। कलहं सः करोति सर्वैः। सः सर्वैः सह कलहं करोति। आगच्छामि वा अहम् अपि सह भवत्या। अहम् अपि भवत्या सह आगच्छामि वा। युद्धं सैनिकः सह करोति शत्रुभिः। सैनिकः शत्रुभिः सह युद्धं करोति। करोति वैद्यः सह रोगिभिः सम्भाषणम्। वैद्यः रोगिभिः सह सम्भाषणं करोति। ललिता सह कृतवती चर्चाम् अध्यापिकाभिः। ललिता अध्यापिकाभिः सह चर्चां कृतवती। अनन्तरमस्ति विना इति एकः शब्दः। यथा सः इत्यस्य प्रयोगे तृतीयाविभक्तेः प्रयोगः भवति, तथैव विना इत्यस्य प्रयोगे अपि तृतीयाविभक्तेः प्रयोगः भवति। अतः इदानीम् उदाहरणं दृष्ट्वा अन्यवाक्यानि लिखतु इति सूचना अस्ति। उदाहरणम् अस्ति, जलेन विना मीनः न जीवति। जीवनं कठिनम्। जीवनं कठिनम् इति अर्धं वाक्यमस्ति। किं वक्तुं शक्यते? जलेन विना जीवनं कठिनं, धनेन विना जीवनं कठिनम् इति वा वक्तुं शक्यते। वाहनं न चलति। इन्धनेन विना वाहनं न चलति। अहं विद्यालयं न गच्छामि। केचन छात्राः वदन्ति,
पुस्तकेन विना अहं विद्यालयं न गच्छामि। अन्ये वदन्ति अहं स्यूतेन विना विद्यालयं न गच्छामि। एवं किमपि वक्तुं शक्यते। अत्र एका विशेषसूचना अस्ति। जलं विना मीनः न जीवति इत्यादृशः प्रयोगः, नाम जलं विना द्वितीयाविभक्तेः प्रयोगः कृतः अस्ति। अतः द्वितीयाविभक्तिसहितः प्रयोगः अपि शुद्धः एव। मित्राणि, वयम् अग्रिमे पाठे पुनः मेलिष्यामः। धन्यवादाः। नमो नमः।